ॐ ह्रां ह्रीं ह्रौं शः सूर्याय नमः। आज आप दिव्य सूर्याथर्व शीर्षम स्तोत्र श्रवण करने वाले हैं। भगवान सूर्य का यह स्तोत्र विशेष माना जाता है, जिसमें भगवान सूर्य की महिमा का वर्णन किया गया है। भगवान सूर्य अथर्व शीर्षम एक ऐसा स्त्रोत है कि इस स्त्रोत का जो व्यक्ति पाठन करता है या इस स्त्रोत को नित्य प्रतिदिन श्रवण करता है, उसके जीवन से, मन से, तन से, घर से, परिवार से हर तरह की नकारात्मक ऊर्जा दूर होती है, बुद्धि प्रखर होती है और उजेला हर जगह फैलता रहता है। और आप तो जानते हैं कि जिस जगह प्रकाश होगा वहां नकारात्मक ऊर्जा बिल्कुल नहीं हो सकती। भगवान सूर्य का यह स्त्रोत पाठ करने से और श्रवण करने से ग्रह बाधा शांत होती है। भगवान सूर्य ग्रहों के राजा माने जाते हैं और स्वाभाविक है कि इनके स्त्रोत का यदि हम पाठन करते हैं और श्रवण करते हैं तो हमारे जीवन में, कुंडली में किसी भी प्रकार का ग्रह हस्तक्षेप कर रहा हो, कोई भी ग्रह हमारी उन्नति में बाधा बन रहा हो, वह ग्रह शांत होता है और भगवान सूर्य की कृपा से हर प्रकार के कार्य में हमें सफलता मिलती है। यह स्त्रोत रोग दोष को शांत करने वाला है और समस्त प्रकार की बुराइयों को दूर करने वाला है, कलह कलेश मिटाने वाला है। भगवान सूर्य का ध्यान करते हुए नित्य प्रतिदिन इस स्त्रोत को श्रवण करना चाहिए और प्रयास ये भी करना चाहिए कि इस स्त्रोत का हम पाठन भी कर पाए। हमारे जीवन से समस्त प्रकार की व्याधियां इस स्त्रोत के प्रभाव से दूर हो जाएंगी। चलिए सुनते हैं दिव्य सूर्य शीर्षम, जो कि हमने लगातार श्रवण के लिए उपलब्ध कराया है। सुनते रहिए। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः, गायत्री छन्दः, आदित्यो देवता, हंसः सोऽहमग्नि, नारायणयुक्तं बीजं, हल्लेखा शक्तिः, वियदादिसर्गसंयुक्तं कीलकं, चतुर्विधि पुरुषार्थ सिद्ध्यर्थे विनियोगः। ॐ षट् स्वरारूढेन बीजेन खडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्योन्नमात्मा। नमस्ते आदित्य, त्वमेव केवलं कर्म कर्तासि, त्वमेव प्रत्यक्षं ब्रह्मासि, त्वमेव प्रत्यक्षं विष्णुरसि, त्वमेव प्रत्यक्षं रुद्रोऽसि, त्वमेव प्रत्यक्षं ऋगसि, त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षमथर्वासि, त्वमेव सर्वं छन्दोऽसि। आदित्याद्वायुर्जायते, आदित्याद्भूमिर्जायते, आदित्यादापो जायन्ते, आदित्याज्ज्योतिर्जायते, आदित्याद्व्योम दिशो जायन्ते, आदित्याद्देवा जायन्ते, आदित्याद्वेदा जायन्ते, आदित्यो वा एष एतन्मण्डलं तपसि। आशावादित्यो ब्रह्म, आदित्योऽन्तः करणमनोबुद्धिचित्ताहङ्काराः, आदित्यो वै व्यानः समानोदानापानप्राणाः, आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः, आदित्यो वै वाक्पाणिपादपायुपस्थाः, आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमन विसर्गानन्दा आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः नमो मित्राय भानवे मृत्युर्मां पाहि भ्राजिष्णवे विश्वहेतवे नमः। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो राशतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म ध्रणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्या इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति अभक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत्संभाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठे सद्योत्पन्न पञ्चमहापातकात् प्रमुच्यते। शैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत। यैतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थान् लभते। त्रिकालमे तज्जप्त्वा कृतौ शतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः सुशान्तिर्भवतु। ॐ आदित्याय च विद्महे भास्कराय च धीमहि तन्नो सूर्यः प्रचोदयात्। सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्नि नारायणयुक्तं बीजं हल्लेखा शक्तिः वियदादिसर्गसंयुक्तं कीलकं चतुर्विधि पुरुषार्थ सिद्ध्यर्थे विनियोगः। ॐ षट्स्वरारूढेन बीजेन खडङ्गं रक्ताम्बुजसंस्थितं सप्तास्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्योन्नमात्मा नमस्ते आदित्य त्वमेव केवलं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं रगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोऽसि। आदित्याद्वायुर्जायते आदित्याद्भूमिर्जायते आदित्यादापो जायन्ते आदित्याज्ज्योतिर्जायते आदित्याद्व्योम दिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपसि आशावादित्यो ब्रह्म आदित्योऽन्तः करणमनो बुद्धिचित्ताहङ्काराः आदित्यो वै व्यानः समानो दानापान प्राणाः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायुपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनागमनविसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः नमो मित्राय भानवे मृत्योर्मां पाहि भ्राजिष्णवे विश्वहेतवे नमः। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो राशतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घ्रणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्या इति त्रीण्यक्षराणि एतस्यैव सूरस्याष्टाक्षरो मनुः यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत्संभाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखो अभिमुखः पठेत्। सद्योत्पन्न पञ्चमहापातकात् प्रमुच्यते। शैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत। यैतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थान् लभते। त्रिकालमेतज्जप्त्वा कृतौ शतफलमवाप्नोति। यो हस्ताद्वितीये जपति स महामृत्युं तरति, स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः सुशान्तिर्भवतु। ॐ आदित्याय च विद्महे भास्कराय च धीमहि तन्नो सूर्यः प्रचोदयात्। सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्नि नारायणयुक्तं बीजं हल्लेखा शक्तिः वियदादिसर्गसंयुक्तं कीलकं चतुर्विधि पुरुषार्थ सिद्ध्यर्थे विनियोगः। ॐ षट्स्वरारूढेन बीजेन खडङ्गं रक्ताम्बुजसंस्थितं सप्तास्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्योन्नमात्मा नमस्ते आदित्य त्वमेव केवलं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं रगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोऽसि। आदित्याद्वायुर्जायते आदित्याद्भूमिर्जायते आदित्यादापो जायन्ते आदित्याज्ज्योतिर्जायते आदित्याद्व्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपसि आशावादित्यो ब्रह्म आदित्योऽन्तः करणमनो बुद्धिचित्ताहङ्काराः आदित्यो वै व्यानः समानोदानापानप्राणाः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायुपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमन विसर्गानन्दा आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः नमो मित्राय भानवे मृत्युर्मां पाहि भ्राजिष्णवे विश्वहेतवे नमः। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो राशतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म ध्वनिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्या इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति अभक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत्संभाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठे सद्योत्पन्न पञ्चमहापातकात् प्रमुच्यते। शैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत। यैतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थान् लभते। त्रिकालमे तज्जप्त्वा कृतौ शतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः सुशान्तिर्भवतु। ॐ आदित्याय च विद्महे भास्कराय च धीमहि तन्नो सूर्यः प्रचोदयात्। सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्नि नारायणयुक्तं बीजं हल्लेखा शक्तिः वियदादिसर्गसंयुक्तं कीलकं चतुर्विधि पुरुषार्थ सिद्ध्यर्थे विनियोगः। ॐ षट्स्वरारूढेन बीजेन खडङ्गं रक्ताम्बुजसंस्थितं सप्तास्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः। स्वः। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्योन्नमात्मा नमस्ते आदित्य त्वमेव केवलं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं रगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोऽसि। आदित्याद्वायुर्जायते आदित्याद्भूमिर्जायते आदित्यादापो जायन्ते आदित्याज्योतिर्जायते आदित्याद्व्योम दिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद्वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपसि आशावादित्यो ब्रह्म आदित्योऽन्तः करणमनो बुद्धिचित्ताहङ्काराः आदित्यो वै व्यानः समानोदानापानप्राणाः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायुपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमनविसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः नमो मित्राय भानवे मृत्योर्मां पाहि भ्राजिष्णवे विश्वहेतवे नमः। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो राशतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घ्रणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्या इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति अभक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत्संभाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखो सूर्याभिमुखः पठेत्। सद्योत्पन्न पञ्चमहापातकात् प्रमुच्यते। चैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत। यैतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थान् लभते। त्रिकालमे तज्जप्त्वा कृतौ शतफलमवाप्नोति। यो हस्ताद्वितीये जपति स महामृत्युं तरति, स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः सुशान्तिर्भवतु। ॐ आदित्याय च विद्महे भास्कराय च धीमहि तन्नो सूर्यः प्रचोदयात्।